संसमिद्युवसे वृषन्नग्ने विश्वान्यर्यः हिलस्पदे समिध्यसे सनो वसून्याभर ॐ संगच्छध्वं संवदध्वं संवो मनसि जानताम् देवाभागं यथा पूर्वे सञ्जानाना उपासते ॐ समानो मन्त्र समिति समानि समानं मनः सचित्तमेषां समानं मन्त्रमभिमन्त्र एवः समानेन वो हविषा जुहोमि ॐ समानीव आकृतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वः सुसहासति ॐ शान्तिः शान्तिः शान्तिः। वेदमाता भारत माता गो माता गंगा माता तुलसी माता साध्वी सीता माता मर्यादा पुरुषोत्तमः श्रीरामचन्द्रः साध्वी रुक्मिणी माता योगेश्वरः श्रीकृष्णचन्द्रः रामभक्त हनुमान् महर्षि दयानंद सरस्वती सर्वेभ्यो नमस्ते।